राम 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 सर्वेभ्यः स्वागतम्। वेलकम टू लर्निंग टू चैंट श्रीमन्नारायणीयम् क्लास 83। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला जनकः शङ्करो देवः तं वन्दे कुञ्जराननम् पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। We will start revision from the Shakam 47.1 Rathotthata. एकदा दधिविमाथकारिणीं मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्य पपिवान् पयोधरौ अर्धपीतकुचकुड्मले त्वयि स्निग्धहास मधुराननाम्बुजे दुग्धमीशदहने परिसृतं धर्तुमाशु जननी जगामते सामिपीतरसभङ्गसङ्गतक्रोधभार परिभूतचेतसा मन्थदण्डमुपगृह्य पाटितं हन्तदेवदधिभाजनं त्वया उच्चलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरवद्ददर्श सा सद्य एव दधि विस्तृतं क्षितौ वेदमार्गपरिमार्गितं रुषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतिन्युलूखने दीयमाननवनीतमोदवे। Amogha from Shloka 6. त्वां प्रगृह्य बत भीतिभावना भासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरः बन्धनाय रशनामुपाददे बन्धुमिच्छति यमेव सज्जनः तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रशना गुणान् बहून् द्व्यङ्गुलो नमखिलं किलैक्षत विस्मितोत्स्मितसखी जनेक्षितां स्विन्नसन्नवपुषं निरीक्ष्यतां नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः स्थीयतां चिरमुलूखले खले त्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः यद्यपाशसुगमोऽपि भो भवान् संयतः किमु सपाशयानया एवमादिदिविजैरभृष्टुतः वातनाथ परिपाहि मां गदात्। इति श्रीमन्नारायणीये
उलूखलबन्धनं नाम सप्तचत्वारिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। कंटिन्यू अमोघ। अथ अष्टचत्वारिंशत्तमं दशकं मुदासुरौघैस्त्वमुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखलेलगन् अदूरतो द्वौ ककुभाबुदैक्षथाः कुबेरसूनुर्नलकूबराभिधः परो मणिग्रीव इति प्रथाङ्गतः महेशसेवाधिगतः श्रियोन्मदौ चिरङ्किल त्वद्विमुखावखेलताम्। 48.3 no, Ramya. सुरापगायां किलतौ मदोत्कटौ सुरापगायत बहुयौवता वृतौ विवाससौ केलिपरौ सनारदः भवत्पद एक प्रवणः निरैक्षत सुरापगायां किलतौ मदोत्कटौ सुरापगायत बहुयौवता वृतौ विवाससौ केलिपरौ सनारदः भवत्पदैकप्रवणः निरैक्षत सुरापगायां किलतौ मदोत्कटौ सुरापगायत् बहुयौवत सुरापगायत बहुयौवता वृतौ
बहुयौवतावृतौ सुरापगायद् बहुयौवतावृतौ सुरापगायद्बहुयौवतावृतौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलिपरौ स नारदः विवाससौ केलिपरौ स नारदः विवाससौ केलिपरौ स नारदः भवत्पदैकप्रवणो निरैक्षत भवत्पदैकप्रवणो निरैक्षत भवत्पदैकप्रवणो निरैक्षत Tell the whole shloka. सुरापगायाङ्किलतौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलिपरौ स नारदः भवत्पदैकप्रवणो निरैक्षत सुरापगायाङ्किलतौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलिपरौ स नारदः भवत्पदैकप्रवणो निरैक्षत Good. Arjun, shloka 4. Bhiya. And I cannot see the next slide. Bhiya. Bhiya, Bhiya, Priyalokam. Priyalokam, Priyalokam, Upatta. Upatta, Upatta, Vasasam. Vasasam, Vasasam, Puro nirikshya. Puro nirikshya, Puro nirikshya, Api madandha. Api madandha, Api madandha, Chetasau. Chetasau, Chetasau, Imau bhavat-bhakti. Imau bhavat-bhakti, Imau bhavat-bhakti, Upashanti. Upashanti, Upashanti, Siddhaye. Siddhaye, Siddhaye, Munirjagau. Munirjagau, Munirjagau, Shantimrite. Shantimrite, Shantimrite, Kutas-sukham. Kutas-sukham, Kutas-sukham, Bhiya priyalokam. Bhiya priyalokam, Bhiya priyalokam, Upattavasasam. Upattavasasam, Upattavasasam, Upattavasasam. Upattavasasam, Upattavasasam, Puro nirikshapi. Puro nirikshapi, Puro nirikshapi, Madandhachetasau. Madandhachetasau, Madandhachetasau, Imau bhavat-bhakti. Imau bhavat-bhakti, Imau bhavat-bhakti, Upashanti siddhaye. Upashanti siddhaye,
उपशान्ति सिद्धये मुनिर्जगौ शान्तिं मुनिर्जगौ शान्तिं ऋते कुतः सुखम् ऋते कुतः सुखम् भिया प्रियालोकमुपात्तवाससम् भिया प्रियालोकमुपात्तवाससम् भिया प्रियालोकमुपात्तवाससम् पुरो निरीक्ष्यापि मदान्धचेतसौ पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् मुनिर्जगौ शान्तिमृते कुतः सुखम् मुनिर्जगौ शान्तिमृते कुतः सुखम् भिया प्रियालोकमुपात्तवाससम् पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् भिया प्रियालोकमुपात्तवाससम् पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम्. Good. Next shloka 48.5. युवाम् अवाप्तौ ककुभ आत्मतां चिरं हरिन्निरीक्ष्य अथ पदम् स्वमाप्नुतम् इतीरितौ तौ भवदीक्षण स्पृहाम् गतौ व्रजान्ते ककुभौ बभूवतुः युवामवाप्तौ ककुभात्मताञ्चिरम् हरिन्निरीक्ष्याथ पदं स्वमाप्नुतम् इतीरितौ तौ भवदीक्षणस्पृहाम् गतौ व्रजान्ते
गतौ व्रजान्ते ककुभौ बभूवतुः ककुभौ बभूवतुः ककुभौ बभूवतुः युवामवाप्तौ ककुभात्मताञ्चिरम् युवामवाप्तौ ककुभात्मतां चिरम् युवामवाप्तौ ककुभात्मतां चिरम् हरिन्निरीक्ष्याथ पदं स्वमाप्नुतम् हरिं निरीक्ष्याथ पदं स्वमाप्नुतं हरिं निरीक्ष्याथ पदं स्वमाप्नुतं हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इतीरितौ तौ भवदीक्षणस्पृहाम् इति ऋतौ तौ भवदीक्षणस्पृहाम् इति ऋतौ तौ भवदीक्षणस्पृहाम् गतौ व्रजान्ते ककुभौ बभूवतुः गतौ व्रजान्ते ककुभौ बभूवतुः गतौ व्रजान्ते ककुभौ बभूवतुः. In the fourth line, Gatau Vrajante, the Aukara and Va. It is there in the previous shloka also. Not so I think. Here. Yau Vata is there. It's a little difficult because Au and then Ba, both the lips come and then the teeth comes into play. So Yau and then Vata. Yau Vata. So that's a little difficult to say. It becomes Yavvata. You should not say Yavvata. And also there is no samyukta akshara, so you can't say yavvata with vakara being vitva also. You have to say yavvata. So you have to make that practice, and similarly here also. And since here it is two different words, you can also give a pause, a very slight pause. Gatau vrajante, to make it very clear. You can say gatau vrajante, then the vakara, the teeth will not touch your lips. If you say gatau vrajante, then if you say gatam vrajante, aukara will not be heard. So there should be that slight miniature pause. Gatau vrajante, aukara should come without the teeth, and vrajante should come with the teeth touching the lips. So that should come, the whole shloka twice. युवामवाप्तौ ककुभात्मतां चिरम् हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहाम् गतौ व्रजान्ते ककुभौ बभूवतुः युवामवाप्तौ ककुभात्मतां चिरम् हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहाम् गतौ व्रजान्ते ककुभौ बभूवतुः. Next shloka. Atandram Indra Druyugam Indradruyugam Tathavidham Sameyushaha Mantaragamina Tvaya Tirayita Ulukhala Rodhina Nirdhutau
निर्धुतौ चिराय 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 जीर्णौ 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 परिपातितौ तरु परिपातितौ तरु परिपातितौ तरु. Second line, it is only Sameyusha, even while splitting. There is no Visarga even while splitting. They said, told the Visarga here by mistake. Atandramindra. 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 Druyugan tatha vidham. Druyugam tatha vidham. Druyugam tatha vidham. Sameyusha manthara. Sameyusha manthara. Sameyusha manthara. Gaminatvaya. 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 Tirayita. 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 Tirayito lokhala. Tirayito lukhala. Tirayito lukhala. Rodha nirdhutau. Rodha nirdhrutau. Nirdhutau. Rodha nirdhrutau. Rodha nirdhrutau. Chiraya jeernau. Chiraya jeernau. Chiraya jeernau. Paripatitau taru. Paripatitau taru. Paripatitau taru. Atandramindradruyugan tatha vidham. Atandramindradruyugam tatha yudham. Tatha vidham. तथा विधम् atandramindradruyugam तथा विधम् Sameyusha manthara gaminatvaya. समेयुषा मन्थरगामिना त्वया समेयुषा मन्थरगामिना त्वया Tirayito lokhala rodha nirdhutau. तिरायितो लूखलरुद्धा निर्धृतौ Rodha nirdhutau. रोधनिर्धृतौ तिरायितो लूखल रोधनिर्धृतौ तिरायितो लूखल रोधनिर्धृतौ Chiraya jeernau paripatitau taru. चिराय जीर्णौ परिपातितौ तरु चिराय जीर्णौ परिपातितौ तरु Twice. अतन्द्रमिन्द्रद्रुयुगं तथाविधम् समेयुषा मन्थरगामिना त्वया तिरायितो लूखलरोधनिर्धृतौ चिराय जीर्णौ परिपातितो तरु Tau परिपातितौ तरु आतन्द्रमिन्द्रद्रुयुगं तथाविधम् समेयुषा मन्थरगामिना त्वया तिरायितो लूखलरोधनिर्धृतौ चिराय जीर्णौ परिपातितौ तरु Good. Next shloka, Amogha. Abhaji. अभाजी अभाजी Shakhidvitayam. शाखिद्वितयम् शाखिद्वितयम् Yada tvaya. यदा त्वया Tadaiva. तदैव तदैव Tad
तद्गर्भतलात् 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 निरेयुषा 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 महात्विषा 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 यक्षयुगेन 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 तत्क्षणात् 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 अभाजिगोविन्द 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 भवानपि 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 स्तवैः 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 अभाजिशाखि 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 द्वितयं यदा त्वया द्वितयं यदा त्वया द्वितयं यदा त्वया तदैव तद्गर्भतलात् तदैव तद्गर्भतलात् तदैव तद्गर्भतलात् निरेयुषा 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 महात्विषा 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 यक्षयुगेन तत्क्षणात् यक्षयुगेन तत्क्षणात् यक्षयुगेन तत्क्षणात् अभाजिगोविन्द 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 भवानपि स्तवैः भवानपि स्तवैः भवानपि स्तवैः अभाजिशाखिद्वितयं यदा त्वया अभाजिशाखिद्वितयं यदा त्वया अभाजिशाखिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा तदैव तद्गर्भतलान्निरेयुषा तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् महात्विषा यक्षयुगेन तत्क्षणात् महात्विषा यक्षयुगेन तत्क्षणात् अभाजिगोविन्द भवानपि स्तवैः अभाजिगोविन्द भवानपि स्तवैः अभाजिगोविन्द भवानपि स्तवैः अभाजिशाखिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् अभाजिगोविन्द भवानपि स्तवैः अभाजिशाखिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् अभाजिगोविन्द भवानपि स्तवैः इहान्य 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 भक्तोऽपि भक्तोऽपि भक्तोऽपि
समेष्यति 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 क्रमात् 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 भवन्तम् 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 एतौ खलु एतौ खलु रुद्रसेवकौ रुद्रसेवकौ मुनिप्रसादात् मुनिप्रसादात् भवदङ्घ्रिम् आगतौ गतौ वृणानौ खलु भक्तिम् उत्तमाम् इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम्
Good. Shloka 9, Arjun. Tatastharut. ततस्तरुत् ततस्तरुत् Daruna. दारुण Dharana. दा Dharana. धारण धारण Is Uddharana. Tatastaru. ततस्तरु ततस्तरु Uddharana. उद्धारण उद्धारण Darunarava. दारुणारव दारुणारव Prakampi. प्रकम्पि प्रकम्पि Sampatini. सम्पातिनि सम्पातिनि Gopamandale. गोपमण्डले गोपमण्डले Vilajjita. विलज्जित विलज्जित Tvajjanani. त्वज्जननी त्वज्जननी Mukhe kshina. मुखे क्षिणा मुखे क्षिणा Vyamokshi. व्यमोक्षी व्यमोक्षी Nandena. नन्देन नन्देन Bhavan. भवान् भवान् Vimokshadaha. विमोक्षदः विमोक्षदः Tatastarudharana. ततस्तरुद्धारण ततस्तरुद्धारण Darunarava. दारुणारव दारुणारव Prakampi sampatini. प्रकम्पि सम्पातिनि प्रकम्पि सम्पातिनि Gopamandale. गोपमण्डले गोपमण्डले Vilajjitatvajjanani. विलज्जितत्वज्जननी विलज्जितत्वज्जननी Mukhe kshina. Mukhe kshina. मुखे क्षीणा मुखे क्षीणा Vyamokshi nandena. व्यमोक्षिनन्देन व्यमोक्षिनन्देन Bhavan vimokshadaha. भवान् विमोक्षदः भवान् विमोक्षदः Tatastarudharana darunarava. ततस्तरुद्धारणदारुणारव ततस्तरुद्धारणदारुणारव Prakampi sampatini gopamandale. प्रकम्पि सम्पातिनि गोपमण्डले प्रकम्पि सम्पातिनि गोपमण्डले Tatastarudharana darunarava. Prakampi sampatini gopamandale. ततस्तरुद्धारणदारुणारव प्रकम्पि सम्पातिनि गोपमण्डले ततस्तरुद्धारणदारुणारव प्रकम्पि सम्पातिनि गोपमण्डले Vilajjitatvajjanani mukhe kshina. विलज्जितत्वज्जननी मुखे क्षिणा विलज्जितत्वज्जननी
त्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः व्यमोक्षिनन्देन भवान् विमोक्षदः व्यमोक्षिनन्देन भवान् विमोक्षदः ततस्तरुद्दारणदारुणारवप्रकम्पि सम्पातिनि गोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः ततस्तरुद्दारणदारुणारवप्रकम्पि सम्पातिनि गोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः। Good. Shloka 10. महीरुहोः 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 मध्यगतः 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 बतार्भकः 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 हरेः प्रभावात् हरेः प्रभावात् हरेः प्रभावात् अपरीक्षतः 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 अधुना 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 इति ब्रुवाणैः इति ब्रुवाणैः इति ब्रुवाणैः गमितः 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 गृहं भवान् गृहं भवान् गृहं भवान् मरुत्पुराधीश्वर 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 पाहि माम् पाहि माम् पाहि माम् गदात् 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 महीरुहोर्मध्ये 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 गतो बतार्भकः गतो बतार्भकः गतो बतार्भकः हरेः प्रभावात् हरेः प्रभावात् हरेः प्रभावात् अपरीक्षतोऽधुना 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 इति ब्रुवाणैः इति ब्रुवाणैः इति ब्रुवाणैः गमितो गृहं भवान् गमितो गृहं भवान् गमितो गृहं भवान् मरुत्पुराधीश्वर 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 पाहि मां गदात् पाहि मां गदात् पाहि मां गदात् महीरुहोर्मध्यगतो बतार्भकः महीरुहोर्मध्यगतो बतार्भकः महीरुहोर्मध्यगतो बतार्भकः हरेः प्रभावादपरीक्षतोऽधुना हरेः प्रभावादपरीक्षतोऽधुना हरेः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् इति ब्रुवाणैर्गमितो गृहं भवान् इति ब्रुवाणैर्गमितो गृहं भवान्
मरुत्पुराधीश्वर पाहि मां गदात् मरुत्पुराधीश्वर पाहि मां गदात् मरुत्पुराधीश्वर पाहि मां गदात् महीरुहोर्मध्यगतो बतार्भकः हरेः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् महीरुहोर्मध्यगतो बतार्भकः हरेः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये नलकूबर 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 मणिग्रीवयोः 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 शापमोक्षन्नाम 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 नलकूबर मणिग्रीवयोः शापमोक्षन्नाम नलकूबर मणिग्रीवयोः शापमोक्षन्नाम नलकूबर मणिग्रीवयोः शापमोक्षन्नाम अष्टचत्वारिंशत्तमम् अष्टचत्वारिंशत्तमम् दशकं समाप्तम् दशकं समाप्तम् इति श्रीमन्नारायणीये नलकूबर मणिग्रीवयोः शापमोक्षन्नाम अष्टचत्वारिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते. Continue next shloka 49. We'll see one shloka in 49. Upendra Vajra, this meter we have seen 11 letters multiple times. Indra Vajra, Upendra Vajra, Upajati. So it's simple. This is Vrindavana Pravesha. Now they move from Gokula, Nanda Gokula to Vrindavana. The whole village moves because of all these activities. Bhavat Prabhava Bhavat Prabhava Bhavat Prabhava Aviduraha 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 Hi Gopaha Hi Gopaha Hi Gopaha Taruprapatadikam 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 Atra Goshthe Can't hear you. Atra Goshthe Atra Goshthe Atra Goshthe Ahetum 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 Utpataganam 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 Vishankya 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 Prayatum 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 Anyatra Manaha Anyatra Manaha Anyatra Manaha Vitenuho Vitenuhu Vitenuhu Bhavat Prabhava Viduraha Bhavat Prabhava Viduraha Bhavat Prabhava Viduraha Hi Gopaha Hi Gopaha Hi Gopaha Taruprapatadikam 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 Atra Goshthe Atra Goshthe
अत्र गोष्ठे अहेतुमुत्पातगणम् अहेतुमुत्पातगणम् विशङ्क्य विशङ्क्य प्रयातुमन्यत्र प्रयातुमन्यत्र मनोवितेनुः मनोवितेनुः भवत्प्रभावा विदुरा हि गोपाः भवत्प्रभावा विदुरा हि गोपाः भवत्प्रभावा विदुरा हि गोपाः तरुप्रपातादिकमत्र गोष्ठे तरुप्रपातादिकमत्र गोष्ठे तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य अहेतुमुत्पातगणं विशङ्क्य अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनोवितेनुः प्रयातुमन्यत्र मनोवितेनुः प्रयातुमन्यत्र मनोवितेनुः भवत्प्रभावा विदुरा हि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनोवितेनुः भवत्प्रभावा विदुरा हि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनोवितेनुः. Good. We will stop here with the new shlokas. I will repeat whole of 48 the Dashakam. Before that, a couple of announcements. So all of you stay back. Next week is Deepavali. We will have class. Deepavali is on Thursday. Then Bali Padimi also gets over on Friday. So Saturday we will have class as usual. We come to Dashakam 49. So 49 next class might get over, and then 50 also is also not. The shlokas are small only. So we will finish 50. So next class is on 6th, November 6th, and then November 13th. So November 13th will be halfway through. 50 Dashakams will be completing. So after that, we will have the Parayanam test. Therefore, before that, I plan to have revision for 2 or 3 weeks. So 13th, if we finish 50 Dashakams, then 20th, 27th, and December 4th, maybe 3 weeks, we will have revision. I am planning to involve the students also in the revision. So whoever I will think about it and send you mails. So please be looking at your mails. I am planning on how to involve the student, because online it's a little difficult, and also you will have to practice whichever Dashakam. So 3 weeks of revision if we have till December 3rd. Then December 10th, one class might go for Parayanam test. Across, I think last time whoever participated, all of you know, we had more than 100 participants last time for Parayanam test. So across that whole week, basically around December 10th, we will have the Parayanam test. Now memorization test, a lot of backlog has happened. So the next memorization test, you all wanted to have it after Deepavali. So Deepavali is on 4th, 5th, 6th is class. I plan to have the next memorization test from 7th November. That is November 7th is a Sunday. From that day, we will have memorization test. Memorization test for that will be from 37 to 40 only. So that is 4 Dashakams, okay? Only 4. So from 7 it is reduced to 4 on the request of those who are participating in memorization tests. So for those who have not participated yet, it is a good opportunity to begin now, because it is lesser number of Dashakams and shlokas are very small compared to all the previous set of Dashakams. This set of shlokas are quite small. This is 37. We begin with Krishna Avatar, Asandanandadano, until 40th Dashakam. So shlokas are also small, and we have only 4 Dashakams.
So those who have not participated previously and those who are scared, it is only many of you are just you are more scared than anything else. So just do Sharanagati to Guru Vayurappan, memorize it, and you can do it. If you keep listening every day, twice or thrice, minimum three times, I would say, to all the 4 dashakams, then easily, naturally, you need not even listen while with full concentration. If you're doing some other work and you just put it in the background, it will just come very easily. So that is how our minds are programmed. 4 dashakams is small. After that, from Krishna Avatara, you can by heart till the end. It is anyway a long process, but a start is a start. So it's good to make a beginning, and Krishna Avatara is a nice place to make that beginning. So 37 to 40, if we have it from the week of November 7th, maybe we end it by 10th, and then we will have 41 to 50 remaining by November 13th. So during the revision, maybe now December 1st week, those who do memory test usually, you should tell me, can we have the next 5 dashakams from 41 to 45 again the first week of December? It's about 25 days of preparation enough. And then by December end, we should have 46 to 50 again. So I want to finish till 50 by December end. So if not now, you can send me a mail on how we can divide the next 14 dashakas over the next 2 months. Maximum by January 1st week, we should be able to finish it. Or else the backlog will become too much for both you and us conducting the assessment. So aim to finish till 50. I know many of you, those who usually participate, you already gone till 42, 43, I would believe, in the memorization, assuming that you finished till 36 last time. So you should be well prepared. I hope. Anyway, you can send me a mail of any feedback upon these things. So just keep that in mind. November 7 to 10, this test, December 1st week next, and December last week or something like that. So Parayam test and memorization test, this is the case. Maybe from next week or the week after, I will do the series of discourses on the remaining dashakam starting from 30. So that should be the case. Any other announcement? If you have any doubts, you just type it out. I will read the whole dashakam now. I think that is the announcements as of now. Anything else we will see. So okay. If I missed anything or if you have any doubts, please type it out. I will repeat the dashakam 48 now. अथ अष्टचत्वारिंशत्तमं दशकम् मुदासुरौघैस्त्वमुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखलेलगन् अदूरतो द्वौ ककुभाबुदैक्षथाः कुबेरसूनुर्नलकूबराभिधः परोमणिग्रीव इति प्रथाङ्गतः महेशसेवाधिगतः श्रियोन्मदौ चिरङ्किल त्वद्विमुखावखेलताम् सुरापगायाङ्किलतौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलिपरौ सनारदः भवत्पदैकप्रवणो निरैक्षत भिया प्रियालोकमुपात्तवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवामवाप्तौ ककुभात्मताञ्चिरम् हरिन्निरीक्ष्याथ पदं स्वमाप्नुतम् इतीरितौ तौ भवदीक्षणस्पृहा गतौ व्रजान्ते ककुभौ बभूवतुः अतन्द्रमिन्द्रद्रुयुगं तथाविधम् समेयुषा मन्थरगामिना त्वया तिरायितो लोखलरोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभाजिशाखिद्वितयं यदा त्वया
तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम् ततस्तरूद्गारणदारुणारव प्रकम्पि सम्पाति निगोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षतः महीरुहोर्मध्यगतो बतार्भकः हरेः प्रभावादपरिक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् इति श्रीमन्नारायणीये नलकूबरमणिग्रीवयोः शापमोक्षन्नाम अष्टचत्वारिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते. See this one shloka. भवत्प्रभावा विदुराहि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनो वितेनुः. श्रीहरये नमः. नारायणाखिलगुरो भगवन्नमस्ते. Think if any questions on this thing, and see. Don't think there are many things to clarify. Anyway, we will see again next week, next Saturday. Sarvebhyah Ram Ram Ram. Ram Ram Ram. Namo Namah. Krishnan Mahodaya Namo Namah. नारायणाखिलगुरो भगवन्नमस्ते. अग्रिम सप्ताहान्ते शनिवासरे द्रक्ष्यामः.